पञ्चपञ्चाशं संभाषणम् आम्रशलाटुकर्तनम् शिव सोम राम अत्र आगच्छन्तु एते आम्रशलाटवः आवश्यकाः कः कर्तयितुं शक्नोति अहं तु न शक्नोमि सोमः शिवः वा शक्नुयात् अहमपि न शक्नोमि शिवः अपि न शक्नुयात् तर्हि तान् वृक्षात् उत्पाटयितुं कः शक्नोति मम गृहपार्श्वे गङ्गारामः इति एकः अस्ति सः एतादृशकार्ये अतीव चतुरः अस्ति सः उत्पाटयितुं शक्नुयात् अहं तु न शक्नोमि भवन्तः अपि न शक्नुवन्ति तर्हि तं गङ्गारामं सूचयन्तु कः सूचयति अहं तं सूचयितुं शक्नोमि तत्तु निश्चयेन शक्नोति एव श्वः तत् कार्यं समापयन्तु सः तु वृक्षात् उत्पाटयति तान् गृहम् आनेतुं शक्नुवन्ति खलु तत्तु निश्चयेन शक्नुमः सोम शृण्वन्तु अहम् एकसप्ताहं नगरे न भवामि अतः किं किं कार्यं समापयितुं शक्नुवन्ति इति चिन्तयन्तु